ஸ்ரீமத்பாகவத மகாபுராணம் மூன்றாவது ஸ்கந்தம் எட்டாவது அத்தியாயம். ஸ்ரீமத் பாகவத மகாபுராணம் தேர்டு ஸ்கந்தா சாப்டர் 8. பிரம்மதேவர் தோன்றினார். மைத்ரேய உவாச்ச சத்சேவனீயோ பத பூருவம்சோ யல்லோகபாலோ பகவத்பிரதானः बभूविते हाजितकीर्तिमालां पदे पदे नूतनयस्य भीक्ष्णं सोऽहं नृणां क्षुल्लसुखाय दुःखं महद्गतानां विरमाय तस्य प्रवर्तये भागवतं पुराणं यदाह साक्षात् भगवान् ऋषिभ्यः आसीनमुर्व्यां भगवन्तमाद्यं सङ्कर्षणं देवमकुण्ठसत्त्वं विवित्सवत्तत्त्वमत परस्य कुमारमुख्या मुनयोऽन्वपृच्छन् स्वमेव धिष्ण्यं बहुमानयन्तं यं वासुदेवाभिधमामनन्ति प्रत्यग्धृताक्षाम्बुजकोशमीषत् उन्मीलयन्तं विबुधोदयाय स्वर्धुन्युधार्द्रैः स्वजटाकलापैर् उपस्पृशन्तश्चरणोपधानं पद्मं यदर्चन्त्यहि राजकन्याः स प्रेम नानाबलिभिर्वरार्थाः मुहुर्गृणन्तो वचसानुरागः कलत्पदे नास्य कृतानि तज्ज्ञाः किरीटसाहस्रमणिप्रवेक प्रत्योतितोद्धामपनासहस्रं प्रोक्तं किलैतद्भगवत्तमेन निवृत्तिधर्माभिरतायतेन सनत्कुमाराय स चाह पृष्टः साङ्ख्यायनायाङ्गधृतव्रताय साङ्ख्यायन पारमहंस्य मुख्यो विवक्षमाणो भगवद्विभूतिः जगादसोऽस्मद्गुरवेन्विताय पराशरायात बृहस्पतेश्च प्रोवाच मह्यं स दयालुरुक्तो मुनिः पुलस्त्येन पुराणमाद्यं सोऽहं तवैतत्कथयामि वत्स श्रद्धालवे नित्यमनुव्रताय उदाप्लुतं विश्वमिदं तदासीद् यन्निद्रया मीलितधृङ्यमीलयत् अहीन्द्रतल्पे दिशयान एकः कृतक्षणस्वात्मरतौ निरीहः सोऽन्तःशरीरेऽर्पितभूतसूक्ष्मः कालात्मिकां शक्तिमुदीरयानः उवास तस्मिन् सलिले पदे स्वे यथा नलो दारुनिरुद्धवीर्यः चतुर्युगानां च सहस्रमप्सु स्वपन् स्वयोधीरितया स्वशक्त्या कालाख्यया साधितकर्मतन्त्रो लोकानपीतान् ददृशे स्वदेहे तस्यार्थसूक्ष्माभिनिविष्टदृष्टेः अन्तर्गतोऽर्थो रजसातनीयान् गुणेन कालानुगतेन विद्धः शुष्यंस्तदाभिद्यतनाभिदेशात् स पद्मकोश सहसोदधिष्ठत् कालेन कर्म प्रतिबोधनेन स्वरोचिषा तत्सलिलं विशालं विद्योतयन्नर्क इवात्मयोनिः तल्लोकपद्मं स एव विष्णुः प्रावीविशत् सर्वगुणावभासं तस्मिन् स्वयं वेदमयो विधाता स्वयंभुवं यं स्म वदन्ति सोऽभूत् तस्यां स चाम्बोरुहकर्णिकायाम् अवस्थितो लोकमपश्यमानः। परिक्रमन् व्योम्नि विवृत्तनेत्रः चत्वारि लेभेऽनुदिशं मुखानि। तस्माद्युगान्तस्वसनावघूर्ण जलोर्मिचक्रात् सलिलाद्विरूढम् उपाश्रितकञ्जमुलोकतत्त्वं नात्मानमद्धा विदधाधिदेवः। क एष योऽसावहमब्जपृष्ठ एतत्कुतो वाब्जमनन्यतप्सु। अस्ति ह्यदस्तादिह किञ्चनैतद् अधिष्ठितं यत्र सतानुभाव्यं। स इत्थमुद्वीक्ष्य तदब्जनाल नाडीभिरन्तर्जलमाविवेश। नार्वागतस्तत्करनाळनाळ नाभिं विचिन्वंस्तदविन्दताजः। तमस्य पारे विदुरात्मसर्गं विचिन्वतो भूत्सु महांस्त्रिनोमिः। यो देहबाधां भयमीरयानः परिक्षिणोत्यायुरजस्य हेतिः। ततो निवृत्तो प्रतिलब्धकामः स्वधिष्ण्यमासाद्य पुनः स देवः। शनैर्जितश्वासनिवृत्तचित्तो न्यशीतधारूढसमाधियोगः। कालेन सोज पुरुषायुषाभि प्रवृत्तयोगेन विरूढबोधः। स्वयं तदन्तर्हृदयेव भातम् अपश्यतापश्यत यन्न पूर्वं। मृणालगौरायतशेषभोग पर्यङ्क एकं पुरुषं शयानं। फनातपत्रायुतमूर्धरत्न द्युभिर्हदत्वान्तयुगान्ततो ये। प्रेक्षां क्षिपन्तं हरितोपलाध्रे सन्ध्याभ्रनीवेरुरुक्ममूर्ध्नः। रत्नोदधारौषधि सौमनस्य वनस्रजो वेणुभुजाङ्घ्रिपाङ्घ्रेः। आयामतो विस्तरतस्वमान देहेन लोकत्रयसङ्ग्रहेण। विचित्रदिव्याभरणांसुकानां कृतश्रियापाश्रितवेषदेहं। पुंसां स्वकामाय विविक्तमार्गैः अभ्यर्चतां कामदुघाङ्घ्रिपद्मं। प्रदर्शयन्तं कृपया नखेन्दु मयूखभिन्नाङ्गुलिचारुपत्रं। मुखेन लोकार्तिहरस्मितेन परिस्फुरत्कुण्डलमण्डितेन। शोणायितेनादरबिम्बभासा प्रत्यर्हयन्तं सुनसेन सुपर्वा। कदम्बकिञ्जल्कपिशङ्गवाससा स्वलङ्कृतं मे कलया निदम्भे। हारेण चानन्तधनेन वत्स श्रीवत्सवक्षस्थलवल्लभेन। परार्ध्यकेयूरमणिप्रवेक पर्यस्तदोर्दण्डसहस्रसाकम्। अव्यक्तमूलं भुवनाङ्घ्रिपेन्द्रम् अहीन्द्रभोगैरतिवीतवल्शम्। चराचरौको भगवन्महीत्रम् अहीन्द्रबन्धुं सलिलोपगूढम्। क्रीडसाहस्रहिरण्यशृङ्गम् आविर्भवत् कौस्तुभरत्नगर्भम्। निवीतमाम्नाय मधुव्रतश्रिया स्वकीर्तिमय्या वनमालया हरिम्। सूर्येन्दुवाय्वग्न्यगमं त्रिधामभिः परिक्रमत्प्राधनिकैर्धुरासदम्। दर्ह्येव तन्नाभिसरसरोजम् आत्मानमम्भ श्वसनं वियच्छ। ददर्श देवो जगतो विधाता नातः परं लोकविसर्गदृष्टिः। स कर्मबीजं रजसोपरक्तः प्रजासिसृक्ष्यन्नियदेव दृष्ट्वा। अस्तौ द्विसर्गाभिमुखस्तमीड्यम् अव्यक्तवर्त्मन्यभिवेशितात्मा. ஸ்ரீமத் மகாபுராணம் மூன்றாவது ஸ்கந்தத்தில் 8வது அத்தியாயம் சம்பூர்ணம். கோபிகா ஜீவனஸ்மரணம். கோவிந்தா கோவிந்தா. நாராயண அகில குரு பகவன் நமஸ்தே.